श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। ततो रावणनीतायाः सीताया शत्रुकर्षणः ततो रावणनीतायाः सीताया शत्रुकर्षणः इयेष पदमन्वेष्टुम् चारणाचरिते पथि इयेष पदमन्वेष्टुम् चारणाचरिते पथि ततो रावणनीतायाः सीताया शत्रुकर्षणः इयेष पदमन्वेष्टुम् चारणाचरिते पथि दुष्करं निष्प्रतिद्वन्द्वम् चिकीर्षन् कर्मवानरः दुष्करं निष्प्रतिद्वन्द्वम् चिकीर्षन् कर्मवानरः समुदग्रशिरोग्रीवो गवां पतिरिवां बभौ समुदग्रशिरोग्रीवो गवां पतिरिवा बभौ दुष्करं निष्प्रतिद्वन्द्वम् चिकीर्षन् कर्मवानरः समुदग्रशिरोग्रीवो गवां पतिरिवा बभौ अथ वैडूर्यवर्णेषु शाद्वलेषु महाबलः अथ वैडूर्यवर्णेषु शाद्वलेषु महाबलः धीरः सलिलकल्पेषु विचचार यथा सुखम् धीरः सलिलकल्पेषु विचचार यथा सुखम् वर्णेषु शाद्वलेषु महाबलः धीरः सलिलकल्पेषु विचचार यथा सुखम् द्विजान् वित्रसयन् धीमान् उरसा पादपान् हरन् द्विजान् वित्रासयन् धीमान् उरसा पादपान् हरन् मृगांश्च सुबहूनिघ्नन् प्रवृद्ध इव केसरी मृगांश्च सुबहूनिघ्नन् प्रवृद्ध इव केसरी द्विजान् वित्रासयन् धीमान् उरसा पादपान् हरन् मृगांश्च सुबहूनिघ्नन् प्रवृद्ध इव केसरी नीललोहितमाञ्जिष्ठ पत्रवर्णैः सितासितैः नीललोहितमाञ्जिष्ठ पत्रवर्णैः सितासितैः स्वभावविहितैश्चित्रैः धातुभिः समलङ्कृतम् स्वभावविहितैश्चित्रैः धातुभिः समलङ्कृतम् नीललोहितमाञ्जिष्ठ पत्रवर्णैः सितासितैः
स्वभावविहितैश्चित्रैः धातुभिः समलङ्कृतम् कामरूपिभिराविष्टम् कामरूपिभिराविष्टम् अभीक्ष्णम् सपरिच्छदैः अभीक्ष्णम् सपरिच्छदैः कामरूपिभिराविष्टम् कामरूपिभिराविष्टम् अभीक्ष्णम् सपरिच्छदैः अभीक्ष्णम् सपरिच्छदैः यक्षकिन्नरगन्धर्वैः यक्षकिन्नरगन्धर्वैः देवकल्पैश्च पन्नगैः देवकल्पैश्च पन्नगैः यक्षकिन्नरगन्धर्वैः यक्षकिन्नरगन्धर्वैः देवकल्पैश्च पन्नगैः देवकल्पैश्च पन्नगैः कामरूपिभिराविष्टम् अभीक्ष्णम् सपरिच्छदैः यक्षकिन्नरगन्धर्वैः देवकल्पैश्च पन्नगैः सतस्य गिरिवर्यस्य सतस्य गिरिवर्यस्य तले नागवरायुते तले नागवरायुते सतस्य गिरिवर्यस्य सतस्य गिरिवर्यस्य तले नागवरायुते तले नागवरायुते तिष्ठन् कपिवरस्तत्र तिष्ठन् कपिवरस्तस्त्र हृदे नाग इवा बभौ हृदे नाग इवा बभौ तिष्ठन् कपिवरस्तत्र तिष्ठन् कपिवरस्तस्त्र हृदे नाग इवा बभौ हृदे नाग इवा बभौ सतस्य गिरिवर्यस्य तले नागवरायुते तिष्ठन् कपिवरस्तत्र हृदे नाग इवा बभौ सतस्य गिरिवर्यस्य सतस्य गिरिवर्यस्य तले नागवरायुते तले नागवरायुते तिष्ठन् कपिवरस्तत्र तिष्ठन् कपिवरस्तत्र हृदे नाग इवा बभौ हृदे नाग इवा बभौ सतस्य गिरिवर्यस्य तले नागवरायुते तिष्ठन् कपिवरस्तत्र हृदे नाग इवा बभौ ससूर्याय महेन्द्राय सूर्याय महेन्द्राय पवनायात्मयोनये पवनायात्मयोनये ससूर्याय महेन्द्राय सूर्याय महेन्द्राय पवनायात्मयोनये पवनायात्मयोनये भूतेभ्यश्चाञ्जलिम् कृत्वा भूतेभ्यश्चाञ्जलिम् कृत्वा चकार गमने मतिम् चकार गमने मतिम् भूतेभ्यश्चाञ्जलिम् कृत्वा भूतेभ्यश्चाञ्जलिम् कृत्वा चकार गमने मतिम् चकार गमने मतिम् ससूर्याय महेन्द्राय पवनायात्मयोनये भूतेभ्यश्चाञ्जलिम् कृत्वा चकार गमने मतिम् अञ्जलिं प्राङ्मुखः कुर्वन् अञ्जलिम् प्राङ्मुखः कुर्वन् पवनायात्मयोनये पवनायात्मयोनये अञ्जलिं प्राङ्मुखः कुर्वन् अञ्जलिम् प्राङ्मुखः कुर्वन् पवनायात्मयोनये पवनायात्मयोनये ततो हि ववृधे गन्तुम् ततो हि ववृधे गन्तुम् दक्षिणो दक्षिणां दिशम् दक्षिणो दक्षिणाम् दिशम् ततो हि ववृधे गन्तुम् ततो हि ववृधे गन्तुम् दक्षिणो दक्षिणां दिशम् दक्षिणो दक्षिणाम् दिशम् अञ्जलिम् प्राङ्मुखः कुर्वन् पवनायात्मयोनये ततो हि ववृधे गन्तुम् दक्षिणो दक्षिणाम् दिशम् प्लवङ्ग प्रवरै दृष्टः प्लवङ्ग प्रवरै दृष्टः प्लवने कृतनिश्चयः प्लवने कृतनिश्चयः प्लवङ्ग प्रवरै दृष्टः प्लवङ्ग प्रवरै दृष्टः प्लवने कृतनिश्चयः प्लवने कृतनिश्चयः ववृधे रामवृद्ध्यर्थम् ववृधे रामवृद्ध्यर्थम् समुद्र इव पर्वसु समुद्र इव पर्वसु ववृधे रामवृद्ध्यर्थम् ववृधे रामवृद्ध्यर्थम्
रामवृद्ध्यर्थम् समुद्र इव पर्वसु समुद्र इव पर्वसु प्लवङ्गप्रवरैर्दृष्टः प्लवने कृतनिश्चयः ववृधे रामवृद्ध्यर्थम् समुद्र इव पर्वसु निष्प्रमाण शरीरः सन् निष्प्रमाण शरीरः सन् लिलङ्घ इषुरर्णवम् लिलङ्घ इषुरर्णवम् निष्प्रमाण शरीरः सन् निष्प्रमाण शरीरः सन् लिलङ्घ इषुरर्णवम् लिलङ्घ इषुरर्णवम् बाहुभ्याम् पीडयामास बाहुभ्याम् पीडयामास चरणाभ्याम् च पर्वतम् चरणाभ्याम् च पर्वतम् बाहुभ्याम् पीडयामास बाहुभ्याम् पीडयामास चरणाभ्याम् च पर्वतम् चरणाभ्याम् च पर्वतम् निष्प्रमाण शरीरः सन् लिलङ्घ इषुरर्णवम् बाहुभ्याम् पीडयामास चरणाभ्याम् च पर्वतम् स च चालाचलश्चापि स च चालाचलश्चापि मुहूर्तम् कपिपीडितः मुहूर्तम् कपिपीडितः स च चालाचलश्चापि स च चालाचलश्चापि मुहूर्तम् कपिपीडितः मुहूर्तम् कपिपीडितः तरूणाम् पुष्पिताग्राणाम् तरूणाम् पुष्पिताग्राणाम् सर्वम् पुष्पमशातयत् सर्वम् पुष्पमशादयत् तरूणाम् पुष्पिताग्राणाम् तरूणाम् पुष्पिताग्राणाम् सर्वम् पुष्पमशातयत् सर्वम् पुष्पमशादयत् स च चालाचलश्चापि मुहूर्तम् कपिपीडितः तरूणाम् पुष्पिताग्राणाम् सर्वम् पुष्पमशादयत् तेन पादपमुक्तेन तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना पुष्पौघेन सुगन्धिना तेन पादपमुक्तेन तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना पुष्पौघेन सुगन्धिना सर्वतः संवृतः शैलो सर्वतः संवृतः शैलो बभौ पुष्पमयो यथा बभौ पुष्पमयो यथा सर्वतः संवृतः शैलो सर्वतः संवृतः शैलो बभौ पुष्पमयो यथा बभौ पुष्पमयो यथा तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना सर्वतः संवृतः शैलो बभौ पुष्पमयो यथा तेन चोत्तमवीर्येण तेन चोत्तमवीर्येण पीड्यमानः स पर्वतः पीड्यमानः स पर्वतः तेन चोत्तमवीर्येण तेन चोत्तमवीर्येण पीड्यमानः स पर्वतः पीड्यमानः स पर्वतः सलिलम् सम्प्रसुस्राव सलिलम् सम्प्रसुस्राव मदम् मत्त इव द्विपः मदमत्त इव द्विपः सलिलम् सम्प्रसुस्राव सलिलम् सम्प्रसुस्राव मदम् मत्त इव द्विपः मदमत्त इव द्विपः तेन चोत्तमवीर्येण पीड्यमानः स पर्वतः सलिलम् सम्प्रसुस्राव मदमत्त इव द्विपः पीड्यमानस्तु बलिना पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः महेन्द्रस्तेन पर्वतः पीड्यमानस्तु बलिना पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः महेन्द्रस्तेन पर्वतः रीतिर्निर्वर्तयामास रीतिर्निर्वर्तयामास काञ्चनाञ्जनराजतीः काञ्चनाञ्जनराजतीः रीतिर्निर्वर्तयामास रीतिर्निर्वर्तयामास काञ्चनाञ्जनराजतीः काञ्चनाञ्जनराजतीः पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः रीतिर्निर्वर्तयामास काञ्चनाञ्जनराजतीः
श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः ततो रावणनीतायाः सीताया शत्रुकर्षणः ईश पदमन्वेष्टुम् चारणाचरिते पथि दुष्करम् निष्प्रतिद्वन्द्वम् चिकीर्षन् कर्म वानरः समुद्रशिरो ग्रीवो गवाम् पतिर्वाबभौ अथ वैडूर्यवर्णेषु शाद्वलेषु महाबलः धीरः सलिलकल्पेषु विचचार यथा सुखम् द्विजान् विद्रासयन् धीमान् नुरसा पादपान्हरन् मृगांश सुबहून् निघ्नन् प्रवृद्ध इव केसरी नीललोहितमाञ्जिष्ट पत्रवर्णैः सितासितैः स्वभावविहितैश्चित्रैः धातुभिः समलङ्कृतम् कामरूपिभिराविष्टम् अभीष्टम् सपरिच्छदैः यक्ष किन्नर गन्धर्वैः देवकल्पैश्च पन्नगैः सदस्य गिरिवर्यस्य तले नागवरायुधे तिष्ठन् कपिवरस्तत्र हृदे नाग इवाबभौ स सूर्याय महेन्द्राय पवनायास्मयोनये भूतेभ्यश्चाञ्जलिम् कृत्वा चकार गमने मतिम् अञ्जलिम् प्रामुखः कुर्वन् पवनायात्मयोनये ततो हि ववृधे गन्तुम् दक्षिणो दक्षिणाम् दिशम् लवङ्गप्रवरै दृष्टः प्लवने कृतनिश्चयः ववृधे रामवृद्ध्यर्थम् समुद्र इव पर्वसु निष्प्रमाण शरीरः सन् निलङ्घयिषुरर्णवम् बाहुभ्याम् पीडयामास चरणाभ्याम् च पर्वतम् स चालचलश्चापि मुहूर्तम् कपिपीडितः करुणाम् पुष्पिताग्राणाम् सर्वम् पुष्पमशातयत् तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना सर्वतः संवृतः शैलो बभौ पुष्पमयो यथा तेन चोत्तमवीर्येण पीड्यमान सर्वतः सलिलम् सम्प्रसुस्राव मदम् मत्त इव द्विपः पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः श्रीर्विनिवर्तयामास काञ्चनाञ्जनराजतीः